प्रियप्रेक्षकाः अत्र भगवता वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः एकः 40तमः श्लोकः अहमत्र पठामि। व्यावसायात्मिका बुद्धिः येगेह गुरुनन्दन बहुशाखा ह्यनन्दाश्च बुद्धयो व्यवसायिनाम्। अथ श्लोकस्य अस्य पदच्छेदः। व्यावसायात्मिका बुद्धिः एका इह गुरुनन्दन बहुशाखाः हि अनन्दाः च बुद्धयः अव्यवसायिनाम्। अनन्तरं श्लोकस्य अस्य अन्वयः। भो गुरुनन्दन इह व्यावसायात्मिका बुद्धिः एका हि अव्यवसायिनां बुद्धयः बहुशाखाः अनन्दाः च। अथ श्लोकस्य अस्य सारांशश्च। इत्थं कृष्णः अर्जुनं प्रति उपदिशति। भो अर्जुन, निश्चयदार्ढ्य एका बुद्धिः कर्मयोगः एव भवति। अनिश्चयदार्ढ्यानां बुद्धयः बहुशाखायुक्ताः आनन्दाश्च। दृढनिश्चयैः सह प्रवर्तमानाः जनाः एव कर्मयोगमार्गे विजयिष्यन्ति। धन्यवादः।